प्रत्ययम् छन्दांशियस्य परिणानीयस्तं वेद स वेदवीत् अधाश्चौर्ध्वं प्रसृतास्तस्य शाखा गुणा प्रवृद्धा विषय प्रवाल नदसं प्रतिष्ठा अस्मत्थमेनं सुविरूढमूलमसङ्गशस्त्रे न दृढेण चित्त्वां तथा पदं तत्परिमागितव्यं यस्मिन् गतानानि वर्तन्ति भूयः ते सूर्यो न ससङ्गो न पावकः यदगत्वान् निवर्तन्ते तद्धामं परमं मम पश्यन्ति यच्छन्द्रमसि यच्चाग्नो तत्तेजो विद्यमामगं गावा विश्वजहोतानि धारयामि हमोजसा वृष्णामि चोषधि सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो हत्वा प्राणिनं देहमाश्रितः प्राणपानसमायुक्ता वचमज्ञं चतुर्विधा शरणाश्च जाहं हृदि सन्निविष्ट मतः ज्ञानपपोहरं च वेदैश्चैव च चरस्सर्वाणि भूतानि कृतस्तोक्षर उच्यते उत्तमः पुरुषस्तन्य परमा मे तु द्रावतः यो लोको प्रयमाविश्य विवर्त वैस्परः यस्मात्खरमतीतोः मक्षरादविचुत्तमः अतस्त्रीलोकवेदैः च कथिता पुरुषोत्तमम् यो उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगनाम पञ्चदशोऽध्यायः कृष्णारमणमस्तुः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः को नमः हरिः ॐ।